करालबदनां घोरां मुक्तकेशीं मृगजां कालिकां दक्षिणां दिव्यां मुण्डमाला विभूषितां सद्यश्चिन्नशिरःखड्गमामाधोर्ध्वकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्ध्वपाणिकां महामेघप्रभां श्यामां तथा चैव दिगंबरीं कण्ठावसक्तमुण्डालीगलदुर्धिरचर्चितां कर्णावतं सदानीतशवयुग्मभयानकां घोरदंष्ट्रां करालास्यां दीनोन्नतपयोधराम् महामेघ प्रभां श्यामां तथा चैव दिगंबरीं कण्ठावसक्तमुण्डालीगलदुर्धिरचर्चितां कर्णावतं सदानीतशवयुग्मभयानकां घोरदंष्ट्रां करालास्यां दीनोन्नतपयोधराम् ृक्कद्वयगलदरक्तधारा विस्फुरितानां घोररावाण महारौद्रीं स्मशानालयवासिनीं बालार्कमण्डलाकारलोचनकृतयान्वितां तन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोच्चयां अवरूपमहादेवहृदयोपरि संस्थितां शिवाभिर्घोररावाभिः चतुर्दिक्षु समन्वितान् महाकालेन च समं विपरीतरता